श्रीमृत्युञ्जयस्तावम् ॐ रत्नाशानुषडाशनं रजताद्रिशिङ्गनिकेतनं सृञ्जिनीकृतवर्णकेशरः अच्युतानलसायकं क्षिप्रदग्धपुरत्रयं त्रिदशालयभिवविन्दतं चन्द्रशेखरम् आश्रये मम किं करिष्यति वै यमः पञ्चपादावपुष्पं गन्धैपदम्बुजद्वयं शोभितं भाललोचनजातं पावकदग्धमन्मथं विग्रहं भस्मादिदग्धकलेवरं भवनाशिनं बभ्वं वयं चन्द्रशेखरम् आश्रयेत् मम किं करिष्यति वै यमम् मत्वारणं मूकचरमाकृतत्वर्यमनोहरं पङ्कजासनं पद्मालोचनं प्रजितं देवसिन्धुतरङ्गिणी करसिक्तसितोजटाधरं चन्द्रशेखरम् आश्रयेत् मम किं करिष्यति वै यमम् कुण्डलीकृतं कुण्डलेश्वरः कुण्डलं वृषवाहनं नारदादिमुनीश्वरस्तुत वैभवं भुवनेश्वरम् अन्धकान्तं कमाश्रितं मरपादवं शमनान्तकं चन्द्रशेखरम् आश्रयेत् मम किं करिष्यति वै यमम् यक्षराजशक्खं भगक्षिहरं भुजङ्गविभूषणं शैलराजासुतापारस्कृतं चारुवामकलेवरं खेटनीलगलं परशं धारिणीं चन्द्रशेखरम् आश्रये मम किं करिष्यति वै यमम् भेषजं भवरोगिणाम् अखिलं पदत्वपहारिणीं जग्गजग्गविनाशिनीं त्रिगुणात्मकं त्रिभुवनलोचनं भक्तिमुक्तिफलप्रदं निखिलागसङ्गिनीवहरणं चन्द्रशेखरम् आश्रयेत् मम किं करिष्यति वै यमम् भक्तवत्सलं अर्चितं निधिक्ष्मक्षयं हरिदम्बरं सर्वभूतपतिं परात्परं प्रमये मुनुपावमं सोमवारी नमोऽथजातसनं सोमपालितं साकृतिं चन्द्रशेखरम् आश्रयेत् मम किं करिष्यति वै यमम् विश्वसृष्टिविधायिनं पुनरेव पालनतत्परं सहतं अथं प्रपञ्चमशेष लोकानिवासिनं कीरयन्तमहर्निशं गणनाथयुतसमावृतं चन्द्रशेखराश्रयेत् मम किं करिष्यति वै यमम् रुद्रं पशुपतिं स्थानं नीलकण्ठमुपापतिं नमामि शिरसा देवं किं न मृत्युर्करिष्यति कालकण्ठं कलामूर्तिं कालाग्निकालनाशनं नमामि शिरसा देवं किं न मृत्युर्करिष्यति नीलकण्ठं विरूपाक्षं निर्मलं निरुपद्रवं नमामि शिरसा देवं किं न मृत्युर्करिष्यति वामदेवं महादेवं लोकनाथं जगद्गुरुं नमामि शिरसा देवं किं न मृत्युर्करिष्यति देवदेवं जगन्नाथं देवेशमीशभद्रजं नमामि शिरसा देवं किं न मृत्युर्करिष्यति अनन्त अव्ययं सन्तमक्षमालाधरं हरं नमामि शिरसा देवं किं न मृत्युर्करिष्यति अनन्तो आनन्दपरमानित्यं कैवल्यपदाकारणं नमामि शिरसा देवं किं न मृत्युर्करिष्यति सर्गापरगदातारं शिष्टस्थितान्तकारिणं नमामि शिरसा देवं किं न मृत्युर्करिष्यति इति श्रीमृत्युञ्जयो श्रुतं समाप्तम्।